ಮೃದಂಗನಾತ ವೈಷ್ಣವೇಯಿಟ ಅನುಪಮೋಹಳ ಕ್ರಿಕೆಟ ದಾನುಕೇ ಗರ್ಜತಿ ವಿಧಾತ ಬ್ರಹ್ಮ ದೇವತ ಸ್ಲ ಕಂಠಂಕರ ಲಕ್ಷ್ಮೀಕಂಠ ವಿಷ್ಣು ಕಥ ವಿಠಲ ಹರಿಕಿತ್ತ విట్టల <Gã>

మంగళ अधस्वी ज्ञानेश्वराश कलावज्ञीवोद्धरार्थावतारम् कलाङ्काङ्कतेजोऽधिकामोऽधिवक्त्रम् खलाणीशपादापणोदादक्षम् समाधिः भजे ज्ञानदेवम् रम्य सिंहासनस्थम् रम्यसिंहासनस्थम् पदाम्भोजतीजस्फुरदिग्प्रदेशम् विधिन्द्रादिदेवै सदा स्तूयमाणम् समाधिस्तमूर्तिम् भजे ज्ञानदेवम् गदाशङ्खचक्रादिभिर्भाविताङ्गम् चिदानन्दसंलक्षणाट्यस्वरूपम् यमाद्यष्टभेदाङ्गयोगप्रवीणम् समाधिस्थ मूर्तिम् भजी ज्ञानदेवम् लुळायस्य वक्त्राश्रुतिम् पाठयन्तम् प्रतिष्ठान सङ्घसेव्यम्

महेन्द्रायणीतीरभूमौ वसन्तम् समाहि स्थमूर्तिम् भजे ज्ञानदेवम् रणे कृष्णबीवत् सुसंवादभूतो ऋगीतार्थबोधाय ज्ञानेश्वरी वै कृतीनिर्मिता एण च प्राकृतो समाधिस्तमूर्तिम्भी ज्ञानदेवम् चिराभ्याससंयोगसिद्धिर्बलाढ्यो बृहद्व्याघ्रशायी मांसाङ्गदेवः निरीक्षाग्रकुट्यागतं वीतगर्वः समाधिस्थ मूर्तिम् भजे ज्ञानदेवम् क्वचित् नीत्वा स्वयं वेद्यतत्त्वम् न जानासि विष्णोः

बेल वर क्लिक करा शुद्ध सांप्रदायिक चाली कीर्तन प्रवचन कथा पारायण, असे वारकरी संप्रदायाशी संबंधित व्हिडिओ पहा आपणही पहा आणि इतरांनाही आग्रहपूर्वक सांगा